षष्ठपाठः। डॉक्टर केशव बलिराम हेडगेवारः नागपुरनगरे जन्म लब्धवान्। सः बाल्यकाले नागपुर यूनिवर्सिटी उच्चविद्यालये पठितवान्। पठनसमये एकदा विद्यालयपरिदर्शकः आगतवान्। बालकेशवः बालानां नेतृत्वं नीतवान्। यदा परिदर्शकः श्रेणीगृहम् आगतवान् तदा सर्वे वन्दे मातरम् इति उक्तवन्तः। परिदर्शकः कुपितः अभवत्। सः प्रधानाचार्यम् आदिष्टवान्, यः वन्दे मातरं वदति तं निष्कासयतु इति। एतेन केशवः विद्यालयतः निष्कासितः अभवत्। बालकेशवः तरुणः जातः। सः कलिकतानगरीं गतवान्। तत्र चिकित्साशास्त्रं पठितवान्। तस्मिन् समये सः क्रान्तिकारिभिः सह मिलितवान्। देशस्वाधीनतार्थम् आन्दोलनं कृतवान्। कालान्तरे परीक्षाम् उत्तीर्णः सः चिकित्सक इति उपाधिं प्राप्तवान्। जनाः तं डॉक्टर हेडगेवार नाम्ना आहूतवन्तः। भारतस्य उत्थानं हिन्दुसङ्घटनेन एव सम्भवति इति डॉक्टर हेडगेवार महोदयः चिन्तितवान्। अतः सः 1925 ख्रीष्टाब्दे विजयादशमी अवसरे राष्ट्रियस्वयंसेवकसङ्घः स्थापितवान्। अधुना तत् सङ्घटनं विश्वे अद्वितीयम् अस्ति।